ॐ श्रीकृष्णपरब्रह्मणे नमः ॐ श्रीकृष्णपरब्रह्मणे नमः श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता तृतीयोऽध्यायः तृतीयोऽध्यायः कर्मयोगः कर्मयोगः श्रीभगवानुवाच श्रीभगवानुवाच प्रकृतेः क्रियमाणानि प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा अहङ्कार कर्ताहमिति मन्यते कर्ताहमिति मन्यते प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कार विमूढात्मा मन्यते अहङ्कार विमूढात्मा कर्ताहमिति मन्यते प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते कृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो तु महाभा विभागयोः गुणकर्म विभागयोः गुणा गुणेषु वर्तन्ता गुणा गुणेषु वर्तन्ता इति मत्वा न सज्जते इति मत्वा न सज्जते तत्त्ववित् तु महाबाहो गुणकर्म विभागयोः तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणा गुणेषु वर्तन्त इति मत्वा न सज्जते गुणा गुणेषु वर्तन्त इति मत्वा न सज्जते तत्त्ववित् तु महाबाहो गुणकर्म गुणा गुणेषु वर्तन्त इति मत्वा न सज्जते तत्त्ववित्तु महाबाहो गुणकर्म गुणा गुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढाः प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् तान् कृष्ण मन्दान् कृत्स्न विचालयेत् कृत्स्ण विचालयेत् प्रकृतेर्गुणसम्मूढा सज्जन्ते गुणकर्मसु प्रकृतेर्गुण सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्न विचालयेत् तान् मन्दान् कृत्स्न विचालयेत् प्रकृतेर्गुणसम्मूढा सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्न विचालयेत् प्रकृतेर्गुणसम्मूढा सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृष्ण भिन्न मयि सर्वाणि कर्माणि मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा सन्न्यस्याध्यात्मचेतसा निराशिर्निर्ममो भूत्वा निराशिर्निर्ममो भूत्वा युद्धस्व विगतज्वरः युध्यस्व विगतज्वरः मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशिर्निर्ममो भूत्वा विगतज्वरः निराशीर्निर्ममो युद्धस्व विगतज्वरः मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशिर्निर्ममो भूत्वा युद्धस्व विगतज्वरः मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशिर्निर्ममोभूः युद्धस्व विगतज्वरः ये मे मतमिदं नित्यम् ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न शूयन्तो श्रद्धावन्तो न शूयन्तो च्यन्ते तेऽपि कर्मभिः मुच्यन्ते तेऽपि कर्मभिः ये मे मतमिदं नित्यमनुतिष्ठन्ति मानवाः ये मे मतमिदं अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न श्रूयन्तो मुच्यन्ते तेऽपि कर्मभिः श्रद्धावन्तो नूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये मे मतमिदं नित्यमनुतिष्ठन्ति मानवाः श्रद्धावन्तो न श्रूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये मे मतमिदं नित्य ्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न शूयन्तो मोच्यन्ते तेऽपि कर्मभिः हरिः ॐ तत्सत् हरिः ॐ तत्सत्